CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पाठस्य नाम प्रणम्यो देशभक्तोऽयं गोपबन्धुर्महामनः अस्ति। पृष्ठसङ्ख्या 37। चतुर्थः पाठः। पृष्ठस्य उपरितः दक्षिणकोणे एकं QR कोड् अस्ति। QR कोड् मध्ये पाठस्य विषये अतिरिक्तसामग्रीं प्राप्तुं शक्नुमः। अस्मिन् पृष्ठे कक्षायाः दृश्यमस्ति। प्रथमदृश्ये अत्र एकः शिक्षकः अस्ति। सः प्रश्नं पृच्छति। अत्र छात्राः उपविशन्ति, ते उत्तरं वदन्ति। अत्र एकस्यां पट्टिकायां जलप्लावस्य चित्रं दृश्यते। तत्र गृहाणि नष्टानि सन्ति, जनाः दुःखिताः सन्ति। द्वितीयदृश्ये अत्र अपि सः एव आचार्यः उत्थाय तिष्ठति, ते एव छात्राः उपविशन्ति। अत्र पट्टिकायां चिकित्सालयस्य चित्रं दृश्यते। तत्र चिकित्सकः रोगिणं परीक्षते। छात्राः पुनः आचार्यस्य वचनं सावधानतया शृण्वन्ति। एकदा जलप्लावपीडितानां सहायार्थं शिक्षकाः छात्राश्च सभागारे चर्चां कुर्वन्ति। शिक्षकः वदति, नमस्ते छात्राः, ह्यस्तनीं वार्तां श्रुतवन्तः किम्? एका छात्रा उत्तरं ददाति, नमो नमः आचार्य, ओडिशाराज्यस्य केन्द्रपडाजनपदे महानद्यां भयङ्करः जलप्लावः सम्भूतः। जलप्लावेन तत्र महती हानिः सञ्जाता। शिक्षकः वदति, आम् हिमानी, त्वं सत्यं वदसि। जलप्लावेन वासगृहाणि नष्टानि। केचित् अस्वस्थाः चिकित्सालये मृत्युना सह युध्यन्ते। अन्ये च अनाहारेण कष्टं सहन्ते। बहवः गृहपालिताः पशवः अपि नदीस्रोतसा प्रवाहिताः मृताश्च। पुनः एकः बालकः पृच्छति, महोदय, ते सम्प्रति अतिदुःखिताः भवेयुः खलु? पृष्ठसङ्ख्या 37। अस्मिन् पृष्ठे द्वे दृश्ये स्तः। प्रथमदृश्ये एकः अध्यापकः कक्षायां पाठयति। सः श्वेतवस्त्रं धारयति। सः उत्थाय उपविष्टान् शिष्यान् उपदिशति। अत्र एका पट्टिका अस्ति। पट्टिकायाम् एकः पुरुषः अन्यं जनं प्रणमति। अध्यापकः तस्मिन् विषयेषु बालकेभ्यः बालिकाभ्यश्च कथां वदति। द्वितीयदृश्ये अत्र एका पट्टिका अस्ति। पट्टिकायां गोपबन्धोः चित्रं दृश्यते। अत्र सः एव अध्यापकः गोपबन्धोः चित्रं प्रदर्शयति। शिष्यानां समक्षं तस्य गुणान्, सेवाभावं च कथयति। सर्वे शिष्याः ध्यानपूर्वकं शृण्वन्ति। शिक्षकः उत्तरं ददाति, सत्यम् अशोक, ते सर्वे अतिदुःखेन जीवन्ति। अस्माभिः एतादृशानां दुःखितानां सहायता करणीया। यथा उत्कलमणिः गोपबन्धुः जलप्लावपीडितानाम् अवकुण्ठं अकुण्ठं सेवां कृत्वा अद्यापि जनमानसेषु समादृतो अस्ति। एका छात्रा पुनः प्रश्नं पृच्छति, महोदय, एषः गोपबन्धुः कः? शिक्षकः उत्तरं ददाति, भवन्तः सर्वे एतत् चित्रं पश्यन्तु। एषः अस्ति दीनबन्धुः गोपबन्धुः। सम्प्रति वयं तस्य विषये जानीमः। पृष्ठसङ्ख्या 38। अस्मिन् पृष्ठे द्वे दृश्ये स्तः। प्रथमदृश्ये गृहस्य चित्रम् अस्ति। अत्र त्रयः पुरुषाः भोजनं कुर्वन्ति। एकः पुरुषः भूमौ उपविशति, तेन सह संवादं च करोति। एका महिला तस्मै पुरुषेभ्यः भोजनं ददाति। तत्र एकः
अन्यः पुरुषः फलके उपविशति। द्वितीये दृश्ये एकः भिक्षुकः रिपीट् द्वितीये दृश्ये एकः भिक्षुकबालकः अस्ति। सः भोजनाय प्रार्थनां करोति। अत्र एकः अन्यः पुरुषः तस्मै बालकाय भोजनं ददाति। एकदा आचार्य हरिहरदासः सत्यवादी वनविद्यालयस्य सर्वान् अध्यापकान् भोजनाय आमन्त्रितवान्। आमन्त्रिताः सर्वे अतिथयः हस्तपादं क्षालयित्वा आसनेषु उपविष्टवन्तः। बहूनि सुस्वादूनि व्यञ्जनानि कदलीपत्रेषु परिवेशितानि। हसन् गोपबन्धुः अवदत्, अरे, अत्र एकः श्लोकः अस्ति। भोजनस्याति दौर्लभ्यं जीवनाय सुखप्रदं, तदर्थं भोजनं कुर्याः मा शरीरे दयां कुरु। एतत् श्रुत्वा सर्वे उच्चैः हसितवन्तः। तदानीमेव बहिः कश्चन करुणध्वनिः गोपबन्धोः कर्णयोः अगुञ्जत्। मातः मातः, बुभुक्षितो अस्मि, कृपया किञ्चित् भोजनं देहि। दिनत्रयात् किमपि न भुक्तं। भोजनं देहि मातः, भोजनं देहि। आ आ इति क्रन्दनध्वनिं श्रुत्वैव रिपीट् दयाविगलितहृदयः गोपबन्धुः अश्रुपूर्णनयनो अभवत्। किमपि अविचिन्त्य झटिति स्वस्मै परिवेशितं भोजनं हस्ते गृहीत्वा बहिरागतवान्। भिक्षुकञ्च तद्भोजितवान्। पृष्ठसङ्ख्या 39। अस्मिन् पृष्ठे कारागारस्य चित्रमस्ति। कारागारे एकः पुरुषः भूमौ उपविशति। सः लेखनं करोति। अत्र एकः दीपः अपि अस्ति। असौ महान् समाजसेवकः आसीत् गोपबन्धुदासः। असौ सत्यवादी वनविद्यालयस्य अध्यापकः, प्रसिद्धेषु पञ्चमित्रेषु अन्यतमः स्वतन्त्रतासङ्ग्रामी च आसीत्। ओडिशाराज्यस्य पुरीजनपदस्य साक्षीगोपालसमीपे सुवाण्डुग्रामे जन्म लब्धवान्। अध्ययनकालादेव स दरिद्राणां रोगिणां च सेवाम् अकरोत्। सत्यवादी वनविद्यालये स छात्रान् निःशुल्कम् अपाठयत्। निरक्षरता दूरीकरणाय सः सततं यतते स्म। कार्पास वस्त्रनिर्माणाय सः स्वमेव सूत्रप्रस्तुतिम् अकरोत्। जन्मभूमेः दुर्दशाम् अवलोक्य स सर्वदा चिन्ताकुलो भवति स्म। महात्मगान्धेः प्रेरणया भारतीयस्वतन्त्रता-आन्दोलने गोपबन्धुः भागं गृहीतवान्। सः वर्षद्वयं यावत् कारावासं प्राप्तवान्। कारागारे निवसन् सः बन्दीर आत्मकथा, काराकविता, धर्मपद, गोमाहात्म्य, नचिकेता उपाख्यान इत्यादीनि बहुप्रेरणादायिनी पुस्तकानि ओडिया-भाषया विरचितवान्। सर्वदा स्वदेशस्यैव वस्त्राणां वस्तूनां च उपयोगं कृतवान्। मरणासन्नं स्वपुत्रमपि विहाय जलप्लावपीडितान् भारतमातुः सहस्रशः पुत्रान् उद्धर्तुं गृहात् बहिः निर्गतः। समाजसेवत च। देशसेवा तत्परस्य गोपबन्धुवर्यस्य प्रसिद्धं प्रेरणादायकं वचनम् अधुनापि जनमानसेषु राष्ट्रभक्तिं जागरयति। पृष्ठसङ्ख्या 40। अस्मिन् पृष्ठे 7 दृश्यानि सन्ति। प्रथमदृश्ये एकः पुरुषः कटे उपविश्य लेखनं करोति। द्वितीयदृश्ये अनेके वृक्षाः सन्ति। एकं गृहे अस्ति। एकः पुरुषः अस्ति। सः वृक्षस्य अधः कटे उपविश्य बालकान् पाठयति। तृतीयदृश्ये अत्र एकः पुरुषः जले पतित्वा कष्टम् अनुभवति। अन्यः पुरुषः तं जलात् बहिः आनेतुं सहायतां करोति। अत्र जलप्लावस्य चित्रमस्ति।
एतद् दृश्यं परोपकारं सहायतां च दर्शयति। चतुर्थदृश्ये गोपबन्धोः चित्रमस्ति। सः श्वेतवस्त्रं धारयति। पञ्चमदृश्ये एकः वृक्षः अस्ति। वृक्षस्य अधः एकः पुरुषः एकस्मै भिक्षुकाय भोजनं ददाति। षष्ठदृश्ये एकः पुरुषः भूमौ उपविश्य चक्रं चालयति। सप्तमे दृश्ये अनेके जनाः सन्ति। तेषां हस्तेषु भारतस्य राष्ट्रध्वजं शोभते। पृष्ठसङ्ख्या 140। अस्मिन् चित्रे गोपबन्धोः मुखस्य चित्रं दृश्यते। अत्र एका पट्टिका अस्ति। पट्टिकायाम् एकः श्लोकः अस्ति। स्वदेशभूमौ मम लीयतां तनुः स्वदेशलोकास्तदनु प्रयान्तु नु स्वराज्यमार्गे यदि गर्त्यमालिका ममास्ति मांसैः परिपूरितास्तु सा। अत्र एकः श्लोकः उड़ियाभाषायां लिखितम्। मिषु मोर देह ए देश माटिरे देशवासी चाली जान्तु पीठिरे देशर स्वराज्य पथे जेते गाड पुरु तहीं पड़ी मोर मांस हाड। भावार्थः स्वदेशस्य भूमिभागे मम शरीरं विलीनं भवतु। देशवासिनः मम अनुसरणं कुर्वन्तु। देशस्य स्वतन्त्रतानिमित्तं यत्र यत्र प्रतिबन्धकाः गर्ताः सन्ति ते सर्वे गर्ताः मम अस्थिभिः मांसैश्च परिपूर्णाः भवन्तु। असौ सत्यवादी वनविद्यालयस्य दरिद्रनारायणसेवासङ्घस्य सत्यवादी मुद्रणालयस्य समाजः इति दैनिक वार्तापत्रस्य च प्रतिष्ठाता आसीत्। समाजः इति दिनपत्रिका शताधिकवर्षेभ्यः अधुनापि प्रतिदिनं प्रकाश्यते। समाजसेवायै देशसेवायै च तस्य असीमं त्यागम् अनुभवन् वैज्ञानिकः आचार्यः प्रफुल्लचन्द्ररायः गोपबन्धुम् उत्कलमणिः इति उपाधिना सम्मानितवान्। अत्र एकः श्लोकः अस्ति। उत्कलमणिरित्याख्यः प्रसिद्धो लोकसेवकः प्रणम्यो देशभक्तोऽयं गोपबन्धुर्महामनाः। पृष्ठसङ्ख्या 42। अस्मिन् पृष्ठे 5 स्तम्भाः सन्ति। प्रथमस्तम्भस्य शीर्षकम् अस्ति शब्दः। द्वितीयस्तम्भः अर्थः। तृतीयस्तम्भः हिन्दी। चतुर्थस्तम्भः इंग्लिश। पञ्चमः स्तम्भः मातृभाषया अर्थं लिखतः। शब्दः जलप्लावपीडितानाम् अर्थः नद्यां बहुजलप्रवाहेण धनजीवन क्षतिग्रस्तानां। हिंदी बाढ़ पीड़ितों का। इंग्लिश ऑफ फ्लड विक्टिम्स। मातृभाषया अर्थं लिखतः। इति स्तम्भः रिक्तः अस्ति। अयं स्तम्भः छात्रैः स्वयं पूरणीयः। शब्दः नष्टानि अर्थः क्षतिग्रस्तानि। हिंदी नष्ट हुए। इंग्लिश डिस्ट्रॉयड। मातृभाषया अर्थं लिखतः। रिक्त स्थानम्। शब्दः अनाहारेण अर्थः आहारेण विना। हिंदी भोजन न करने से। इंग्लिश बाय एब्स्टेनिंग फ्रॉम फूड। मातृभाषया अर्थं लिखतः। रिक्त स्थानम्। शब्दः नदी स्रोतसा अर्थः नदी जल प्रवाहेण। हिंदी नदी के प्रवाह से। इंग्लिश बाय रिवर करेंट्स। मातृभाषया अर्थं लिखतः। रिक्त स्थानम्। शब्दः अकुंठम अर्थः कुंठम विना। साग्रहम्। हिंदी आग्रहपूर्वक। इंग्लिश जेनरसली। मातृभाषया अर्थं लिखतः। रिक्त स्थानम्। शब्दः समादृतः अर्थः आदर प्राप्तः। हिंदी सम्मानित। इंग्लिश ऑनर्ड। मातृभाषया
अर्थं लिखत रिक्तस्थानं शब्दः सुस्वादूनि व्यञ्जनानि अर्थः रुचिकराणि सूपशाकादीनि हिंदी स्वादिष्ट भोजन इंग्लिश डिलीशियस फूड मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः दौर्लभ्यम् अर्थः कष्टेन लभ्यं हिंदी कष्ट से प्राप्त किया गया इंग्लिश डिफ़िकल्टी इन बीइंग ऑब्टेन्ड मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः निःशुल्कम् अर्थः धनं विना हिंदी निःशुल्क इंग्लिश विदाउट एनी फीस मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः करुणध्वनिः अर्थः विकलस्वरः हिंदी करुणायुक्त ध्वनि इंग्लिश वीपिंग वर्ड्स मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः अगुञ्जत अर्थः गुञ्जनम् अकरोत् हिंदी गूंजा इंग्लिश एकोज मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः बुभुक्षितः अर्थः क्षुधातुरः हिंदी भूखा इंग्लिश हंग्री मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः दयाविगलित हृदयः अर्थः करुणार्ध हृदयः हिंदी दयापूर्ण हृदय वाला अथवा दयालु इंग्लिश कंपैशनेट हर्ट मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः अश्रुपूर्ण नयनः अर्थः अश्रुयुक्तं नेत्रं यस्य सः हिंदी आंसू से भरी हुई आँखों वाला इंग्लिश आइज फिल्ड विद टीयर्स मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः परिवेशितम् अर्थः भोजनार्थं प्रदत्तं कोष्ठक मध्ये अन्नम हिंदी परोसा गया इंग्लिश सर्व्ड मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः पंचमित्रेषु अर्थः पंचसंख्याकेषु मित्रेषु हिंदी 5 मित्रों में इंग्लिश अमंग 5 फ्रेंड्स मातृभाषया अर्थं लिखत रिक्तस्थानं पृष्ठ संख्या 43 शब्दः स्वतंत्रता संग्रामी अर्थः स्वतंत्रता सेनानी हिंदी स्वतंत्रता सेनानी इंग्लिश फ्रीडम फाइटर मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः जन्म लब्धवान अर्थः जन्म प्राप्तवान हिंदी जन्म लिया इंग्लिश वॉज बॉर्न मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः कारावासम् अर्थः कारागृहे बंधनम हिंदी कारागार में रहना इंग्लिश लिविंग इन जेल मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः चिंताकुलः अर्थः चिंतया व्याकुलः हिंदी चिंता से व्याकुल इंग्लिश वरीड मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः देशसेवा तत्परस्य अर्थः देशसेवां कर्तुं तत्परस्य हिंदी देशसेवा हेतु तत्पर का इंग्लिश ऑफ द वन हु इज रेडी टू सर्व द कंट्री मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः सहस्रशः अर्थः सहस्राधिकाः हिंदी हजारों इंग्लिश इन थाउजेंड्स मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः लीयताम् अर्थः विलीनतां यान्तु हिंदी विलीन हो जाएं इंग्लिश इन ब्रैकेट मे इट मर्ज मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः प्रयान्तु अर्थः गच्छन्तु
हिंदी चलें, इंग्लिश इन ब्रैकेट मे दे, वॉक ओवर। मातृभाषया अर्थं लिखत। रिक्तस्थानं। शब्दः गर्तमालिका, अर्थः गर्तानां श्रृंखला, हिंदी गड्ढों की श्रृंखला, इंग्लिश सीरीज ऑफ पॉथहोल्स। मातृभाषया अर्थं लिखत। रिक्तस्थानं। शब्दः अस्थिमांसैः, अर्थः अस्थिभिः मांसैः च, हिंदी हड्डी और मांस से, इंग्लिश विद द बोन्स एंड द फ्लेश ऑफ द बॉडी। मातृभाषया अर्थं लिखत। रिक्तस्थानं। शब्दः दैनिक वार्तापत्रस्य, अर्थः प्रतिदिनं प्रकाशित पत्रस्य, हिंदी दैनिक समाचार पत्र का, इंग्लिश ऑफ द डेली न्यूज़पेपर। मातृभाषया अर्थं लिखत। रिक्तस्थानं। शब्दः असीमम्, अर्थः अतुलनीयम्, हिंदी अपार, इंग्लिश इमेंस स्लैश अनपैरेलल। मातृभाषया अर्थं लिखत। रिक्तस्थानं। शब्दः उत्कलमणिः, अर्थः उत्कलस्य मणिसदृशः उपाधिविशेषः, हिंदी उत्कल की मणि, कोष्ठक में एक उपाधि, इंग्लिश जेम ऑफ ओडिशा इन ब्रैकेट अ टाइटल। मातृभाषया अर्थं लिखत। रिक्तस्थानं। शब्दः सम्मानितवान, अर्थः मानेन प्रशंसितवान, हिंदी सम्मानित किया, इंग्लिश ऑनर्ड। मातृभाषया अर्थं लिखत। रिक्तस्थानं। शब्दः लोकसेवकः, अर्थः जनसेवकः, हिंदी समाज सेवक, इंग्लिश सोशल वर्कर। मातृभाषया अर्थं लिखत। रिक्तस्थानं। शब्दः महामनाः, अर्थः उच्च विचार संपन्नः, हिंदी उच्च विचार वाला, इंग्लिश ब्रॉड माइंडेड। मातृभाषया अर्थं लिखत। रिक्तस्थानं। पृष्ठ संख्या 44। अत्र इदम् अवधेयम् पूर्वरूपसन्धिः। पदस्य अन्ते यदा एकारः अथवा ओकारः भवति तदनन्तरम् अग्रिमपदस्य प्रथमवर्णः अ अकारः भवति तदा पूर्वरूपसन्धिः भवति। तत्र अकारस्य स्थाने अवग्रह इति अवग्रहचिह्नस्य प्रयोगः भवति। उदाहरण देशभक्तो धन अयं, देशभक्तोऽयं, सर्वे धन अपि, सर्वेपि, पशवो धन अपि, पशवोऽपि, बुभुक्षितो धन अस्मि, बुभुक्षितोऽस्मि, अश्रुपूर्णनयनो धन अभवत्, अश्रुपूर्णनयनो भवत्। अभ्यासात् जायते सिद्धिः। प्रथमः प्रश्नः। अधोलिखितानां प्रश्नानाम् एकपदेन उत्तरं लिखत। क समाजदिनपत्रिकायाः प्रतिष्ठाता कः? रिक्तस्थानं। ख गोपबन्धुः कस्मै स्वभोजनं दत्तवान्? रिक्तस्थानं। ग मरणासन्नः कः आसीत्? रिक्तस्थानं। घ गोपबन्धुः केन उपाधिना सम्मानितः अभवत्? रिक्तस्थानं। ग गोपबन्धुः कति वर्षाणि कारावासं प्राप्तवान्? रिक्तस्थानं। द्वितीयः प्रश्नः। एकवाक्येन उत्तरं लिखत। क गोपबन्धुः किमर्थम् अश्रुपूर्णनयनः अभवत्? रिक्तस्थानं। ख कीदृशं पुत्रं विहाय गोपबन्धुः समाजसेवाम् अकरोत्? रिक्तस्थानं। ग गोपबन्धोः कृते उत्कलमणिः इति उपाधिः किमर्थं प्रदत्तः? रिक्तस्थानं। पृष्ठसंख्या 45। घ गोपबन्धुः कुत्र जन्म लब्धवान्? रिक्तस्थानं। गो गोपबन्धुः सर्वदा केषाम् उपयोगं कृतवान्? रिक्तस्थानं। तृतीयः प्रश्नः। कोष्ठके दत्तानि पदानि उपयुज्य वाक्यानि रचयत। अत्र
एका पीतपट्टिका अस्ति। पीतपट्टिकायां पदानि सन्ति। सेवां, सुस्वादूनि, सहायतां, स्वदेशवस्त्राणि। अन्यतमः क रिक्तस्थानं, ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं। चतुर्थः प्रश्नः। अत्र एकः चिकित्सालयस्य दृश्यमस्ति। एकः पुरुषः एकेन बालकेन सह चिकित्सालयं गच्छति। चतुर्थः प्रश्नः। चित्रं दृष्ट्वा पञ्चवाक्यानि रचयत। क रिक्तस्थानं, ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं। पञ्चमः प्रश्नः। समुचितेन पदेन श्लोकं पूरयत। क रिक्तस्थानं ममलीयतां तनुः, ख उत्कलमणिरित्याख्यः प्रसिद्धो रिक्तस्थानं, ग स्वदेशलोकास्तदनु रिक्तस्थानं नु, घ स्वराज्यमार्गे यदि रिक्तस्थानं, ङ रिक्तस्थानं परिपूरितास्तु सा। पृष्ठसङ्ख्या 140। अस्मिन् पृष्ठे उपरितः दक्षिणभागे एकः वृक्षः अस्ति। तस्य वृक्षस्य अधः एकः पुरुषः एकस्मै भिक्षुकाय भोजनं ददाति। स भिक्षुकः वृक्षस्य अधः उपविशति। षष्ठः प्रश्नः। उदाहरणानुसारं क्रियापदं स्त्रीलिङ्गे परिवर्तयत। यथा गतवान्। अस्य प्रश्नस्य उत्तरं लिखितं। गतवती। क प्राप्तवान् रिक्तस्थानं, ख उपविष्टवान् रिक्तस्थानं, ग भुक्तवान् रिक्तस्थानं, घ कृतवान् रिक्तस्थानं, ङ गृहीतवान् रिक्तस्थानं। सप्तमः प्रश्नः। समुचितेन पदेन सह स्तम्भौ मेलयत। अत्र द्वौ स्तम्भौ स्तः। अ इ। अस्तम्भे प्रथमः समाजः, द्वितीयः ममास्थि मांसैः, तृतीयः उत्कलमणिः, चतुर्थः आ इति, पञ्चमः सुस्वादूनि। ईस्तम्भः गोपबन्धुः, व्यञ्जनानि, क्रन्दनध्वनिः, दिनपत्रिका परिपूरितास्तु। अष्टमः प्रश्नः। घटनाक्रमेण वाक्यानि पुनः लिखत। क भिक्षुकञ्च तद्भोजितवान्, ख प्रफुल्लचन्द्ररायः गोपबन्धुम् उत्कलमणिः इति उपाधिना सम्मानितवान्, ग गोपबन्धुः अश्रुपूर्णनयनो अभवत्, घ अतिथयो हस्तपादं क्षालयित्वा आसनेषु उपविष्टवन्तः, ग दिनत्रयात् किमपि न भुक्तं, क रिक्तस्थानं, ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं। पृष्ठसङ्ख्या 47। अस्मिन् पृष्ठे गोपबन्धोः चित्रं दृश्यते। सः श्वेतवस्त्रं धारयित्वा उत्थाय तिष्ठति। योग्यताविस्तारः। अत्र एकः श्लोकः अस्ति। भोजनस्याति दौर्लभ्यं जीवनाय सुखप्रदं, तदर्थं भोजनं कुर्याः मा शरीरे दयां कुरु। पदच्छेदः। भोजनस्य अतिदौर्लभ्यं जीवनाय सुखप्रदं, तदर्थं भोजनं कुर्याः मा शरीरे दयां कुरु। अन्वयः। भोजनस्य अतिदौर्लभ्यं कोष्टकमध्ये विद्यते। जीवनाय सुखप्रदं भोजनं कुर्याः, तदर्थं शरीरे दयां मा कुरु। भावार्थः। भोजनम् अतीव दुर्लभं भवति। जीवनम् अग्रे नेतुं सुखप्रदं भोजनं करणीयम्। अतः शरीरस्य कष्टं विचिन्त्य भोजनविषये कदापि सङ्कोचः लज्जा वा न करणीया इति। उत्कलमणि गोपबन्धुदासस्य जीवनपरिचयः। उत्कलमणिः गोपबन्धुदासः। जन्म
नवदिनाङ्के अक्टोबर् मासस्य 87,1800 जन्मस्थानं सुवाण्डो ग्रामः पुरीजनपदः ओडिशाराज्यं पिता दैत्यारिदासः माता स्वर्णमयी देवी पत्नी मोती देवी एफए उत्तीर्णः 1900 रिभेन्सा महाविद्यालयः कटकम् ओडिशा बीएल उत्तीर्णः षडाधिकं 1900 कलकत्ता विश्वविद्यालयः सत्यवादी वनविद्यालयस्य प्रतिष्ठा नवाधिकं 1900 बिहार ओडिशा व्यवस्थापकसभायाः सदस्यः 17,1900 समाजसाप्ताहिकपत्रिकायाः प्रकाशनं 19,1900 भारतीयजातीय आन्दोलने योगदानं 20,1900 उत्कलमणिः इति उपाधिना सम्मानं 24,1900 पृष्ठसङ्ख्या 48 रचनाः अवकाशचिन्ता बन्दीर आत्मकथा काराकविता धर्मपद गोमहात्म्य नचिकेता उपाख्यान स्वर्गारोहणं कोष्ठक मध्ये साक्षी गोपाले जून मासस्य 17 दिनाङ्के 28,19 सत्यवादी वनविद्यालयः भारतस्य प्रथमः मुक्तविद्यालयः 1909 ख्रीस्ताब्दे अगस्त मासस्य 12 दिनाङ्के साक्षीगोपाल नामके स्थाने प्रतिष्ठापितः पंडितः गोपबन्धुदासः पंडितः नीलकण्ठदासः पंडितः डॉक्टर गोदावरीश मिश्रः पंडितः कृपासिन्धुमिश्रः पंडितः लिङ्गराजमिश्रः आचार्यः हरिहरदासः पंडितः नन्दकिशोरदासः च इत्येषां देशभक्तानां मिलितप्रयासेन अयं निःशुल्क वनविद्यालयः तदानीम् आभारतं प्रतिष्ठाम् अलभत। पञ्चसखायः मिलित्वा समाजसेवां कुर्वन्तः शिक्षाविकासं च कारयन्तः स्वाधीनताआन्दोलनाय जनान् प्रेरयन्ति स्म। परियोजनाकार्यं प्रथमः स्वप्रदेशस्य स्वतन्त्रतासङ्ग्रामिणां नामानि सङ्गृह्य तेषु एकस्य सचित्रां संक्षिप्तजीवनीं लिखत। द्वितीयः जलप्लावपीडितानां सहायार्थं स्वकीयाम् एकां कार्ययोजनां लिखत। इति चतुर्थः अध्यायः समाप्तः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः सरस्वतीमिश्रा, ध्वन्याङ्कनं मोहम्मद् फैजान् खान्, निर्माणसहयोगः कुसुमलता, निर्देशनं तथा निर्माणं विमलेशचौधरी, एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।